पितामह, एकां नूतनां कथां कथयतु। वत्से, त्वं प्रतिदिनं तु कथां शृणोषि। अद्य नीतिश्लोकान् शृणु। नीतिश्लोकाः? आम्, नीतिश्लोकाः। नीतिश्लोकाः नाम सुभाषितानि। किं नाम सुभाषितानि? सुष्ठु भाषितानि इति सुभाषितानि, अर्थात् शोभनानि वचनानि। तानि सर्वदा जनानां हिताय भवन्ति। सुभाषितपठनेन कः लाभः? सुभाषितपठनेन आदर्शमानवजीवननिर्माणाय प्रेरणा प्राप्यते। मानवजीवनस्य सुखाय समृद्धये च सुभाषितानां पठनस्य आवश्यकता अस्ति। यः सुभाषितानि पठित्वा कार्यक्षेत्रे तस्य ज्ञानस्य प्रयोगं करोति, सः बहून् लाभान् प्राप्नोति। अहो सुन्दरं! यदि एवं तर्हि अहं नूनं सुभाषितानि पठिष्यामि। सुभाषितानि स्वकर्तव्यस्य अकर्तव्यस्य च विषये स्पष्टतया मार्गदर्शनं कुर्वन्ति। अतः सर्वे अवश्यं सुभाषितानि पठन्तु। तानि पठित्वा सर्वे जीवनस्य रहस्यम् अवगच्छन्तु, जीवनं सुखमयं च कुर्वन्तु।